सूर्यद्वादशनाम स्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदश्वश्च, अष्टमं च विभावसुः, नवमं दिनकृतप्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशैतानि नामानि प्रातः काले पठेन्नरः, दुःस्वप्ननाशनं सद्यः सर्वसिद्धिः प्रजायते। इति श्री सूर्यद्वादशनाम स्तोत्रं सम्पूर्णम्।